सरस्वती सरपरो हरि गंगा यमुना सरस्वती सरपरो हरि हा धोलोजी ओम अवित्राय ध्रुवा सर्वस्थांगतोऽपि य समृत कुण्डिकाक्षमाय वहन्तु शुचीपनातु माम ओम अवित्राय ध्रुवा सर्वस्थांगतोऽपि य समृत मुण्डिकाक्षमाय वहन्तु शुचीपनातु माम मूसयाच मनों केशवाय नमः माधवाय नमः परमात्मने नमो नमः केशवाय नमः माधवाय नमः परमात्मने नमो नमः केशवाय नमः माधवाय नमः परमात्मने नमो नमः। धोलोजी ओम अवित्राय ध्रुवा सर्वसाङ्गतोऽपि यशमृत पुण्डिकाक्षमाय वहन्त शुचीपनातु मामुपर्षिण्डां शुक्लां वर्धनं देशशीवर्ण चतुर्भुजं पशन्वद्दन्धाय सर्वविघ्नोपरशान्ते पाद्यमर्घमाचुनी जलं च समर्पयामि। पृथ्वी नमो नमः पाद्यमर्घमाचुनी जलं च समर्पयामि। पाद्यमर्घमाचुनी जलं च समर्पयामि। पृथ्वी नमो नमः गन्धलेपनं च समर्पयामि। पृथ्वी नमो नमः गन्धलेपनं च समर्पयामि। पृथ्वी यहाँ से ये लो, ऐसे चिमटा लगाओ, आप थोड़ा आगे हो जाओ। गन्धलेपनं च समर्पयामि। पृथ्वी नमो नमः तिलकं च समर्पयामि। पृथ्वी नमो नमः क्षानं च समर्पयामि। पृथ्वी नमो नमः पत्रपुष्पं च समर्पयामि। पृथ्वी नमो नमः नैवेद्यं च समर्पयामि। पृथ्वी नमो नमः धूपं ग्रापयामि, दीपं दर्शयामि, पुनः सुदजल समर्पयामि। पृथ्वी नमो नमः पुनः सुदजल समर्पयामि। पृथ्वी नमो नमः ईलाफलं ताम्बूलं पुङ्गीफलं च समर्पयामि। पृथ्वी नमो नमः ईलाफलं ताम्बूलं पुङ्गीफलं च समर्पयामि। पृथ्वी नमो नमः हाथ लगा लो जिम। पृथ्वी ताधीता विष्णु चधार्य मां देवी।